ॐ गणनान् त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोतिभिस्सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ श्रीमात्रे नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ वुषन्हवै वाजस्रवसः सर्ववेदसन्दधौ तस्य ह नचिकेता नाम पुत्र आसां तगुंहकुमारगुं सन्तं दक्षिणासु नीयमानासु श्रद्धा विवेश सोमन्यता पीतोदका जग्दतृणा दुग्धदोहानिरिन्द्रियाः अनन्दानामते लोकास्तान् स गच्छति ता ददतु। सहोवाचं पितरं तत कस्मै मां दास्यसीति। द्वितीयं तृतीयं तगुं होवाच मृत्यवे त्वा ददामीति। बहूनामेऽपि प्रथमो बहूनामेमि मध्यमः किग्गस्विध्यमस्य कर्तव्यं यन्मया आद्य करिष्यति। अनुपस्य यदा पूर्वे प्रतिपस्य तदा परे सस्यमिव मर्त्यप्रच्यते सस्यमिव जायते पुनः। वैश्वानरप्रविशत्यति निर्ब्राह्मणो गृहाणु तस्यैतागुं शान्तिं कुर्वन्ति हरवैवस्वतोदकम्। अशाप्रतीके सङ्गतगुं सोनृताञ्चेष्टापूर्ते पुत्रपशुगुश्च सर्वाणु। ये तद्वृङ्क्ते पुरुषस्याल्पमेधसो यस्या नश्नन् वसति ब्राह्मणो गृहे। तिस्रो रात्रिर्यदवास्यैर्गृहामे नश्नन् ब्रह्मन्नतिर्नमस्यः। नमस्तेऽस्तु ब्रह्मन् स्वस्ति मेऽस्तु तस्मा प्रतित्रीन् वरान् वृणीष्व। शान्तसङ्कल्पः सुमना यदा स्याद्वीतमन्युर्गौतमो माभिमृत्यो त्वत्प्रसृष्टं माभिवदेत् प्रतीतये तत्त्रयाणां प्रथमं वरं वृणे। यदा पुरस्ताद्भविता प्रतीत औद्दालकिरारुणिर्मत्प्रसृष्टः सुखगुं रात्रिशयिता वीतमन्युस्त्वान्द्रदृशिवान् मृत्युमुखात् प्रमुक्तम्। स्वर्गे लोके न भयं किञ्चनास्ति न तत्र त्वन्न जरया बिभेति। उभेते द्वाशनाया पिपासे शोकातिगो मोदते स्वर्गलोके। सत्त्वमग्निस्वर्ग्यमध्येषि मृत्यो प्रब्रूहि त्वग्श्रद्ददानाय मह्यं। स्वर्गलोका अमृतत्वं भजन्त ये तद्वितीयेन वृणे वरेण। प्रते ब्रवीमि तदु मे निबोध स्वर्ग्यमग्निन्नचिकेत प्रजाननु। अनन्तलोकाप्तिमदो प्रतिष्ठां विदित्वमेतन्निहितं गुहायां। लोकादिमग्निं तमुवाच तस्मै यायष्टकायावतीर्याय धाव। स चापि तत्प्रत्यवदद्योक्तमद्दास्य मृत्युः पुनरेवाह तुष्टः।
तमब्रवीत् प्रीयमाणो महात्मा वरं तवेहाद्य ददामि भूयः तवैव नाम्ना भवितायमग्निशृङ्काञ्चेमामनेकरूपां गृहाणाम् त्रिनाचिकेतस्त्रिभिरेत्यसन्धिन्त्रिकर्मकृत्तरति जन्म मृत्यु ब्रह्मजज्ञं देवमेढ्यं विदित्वा निचेय्यामागुं शान्तिमत्यन्तमेति त्रिनाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्यागुश्चिनुते नाचिकेतं समृत्युपाशान् पुरतः प्रणोद्य शोकादिगो मोदते स्वर्ग्यलोके एष तेऽग्निर्नचिकेतः स्वर्ग्यो यमवृणीदाद्वितीयेन वरेण एतमग्निं तवैव प्रवक्ष्यन्ति जनासस्तृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्येऽस्तीत्येकेनायमस्तीति चैके एतद्विद्यामनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोऽसि रतिमासृजैनं देवैरत्रापि विचिकित्सितं किल त्वं च मृत्यो यन्न सुज्ञेयमात्ता वक्ता स्यास्यद्वा दृगण्यो न लभ्यो नान्यो वरस्तुल्यजेतस्य कश्चित् शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्तिहिरण्यमस्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीवशरदो यावदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि ये कामा दुर्लभा मर्त्यलोके सर्वान् कामान् चन्दत प्रार्थयस्व इमा रामाः सरदाः सतूर्या न हि दृशालम्बनीया मनुष्यैः अभिर्मत्प्रत्ताभिपरिचारयस्व नचिकेतो मरणं मानुप्राक्षीः स्वभावामर्त्यस्य यदन्तकैतः सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाहास्तव नृत्यगीते न वित्तेन तर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्मचेत्त्वा जीविष्यामो यावदेशिष्यसि त्वं वरस्तु मे वरणीयः स एव अजीर्यताममृतानामुपेत्य जीर्यन्मत्यक्वदस्तप्रजाननु अभिध्यायन् वर्णरतिप्रमोदान् अतिदीर्घे जीविते को रमेता यस्मिन्निदं विचिकित्सन्ति मृत्यो यः साम्पराये महति ब्रूहि नस्ततु योऽयं वरो गूढमनुप्रविष्टो नान्यं तस्मान्नचिकेता वृणीते अस्य श्रेयोऽन्यदुतैव प्रेयस्ते उभेनानार्दे पुरुषगुंसि नीतः तयो श्रेय आददानस्य साधु भवति हीयतेऽदाद्य उप्रेयो वृणीते श्रेयश्च प्रेयस्य मनुष्यमेतस्तौ सम्परीत्य विविनक्तिधीरः श्रेयो हि धीरोऽभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमाद्वृणीते सत्वं प्रियान् प्रियरूपागुश्च कामानभिध्यायन्नचिकेतोऽत्यस्राक्षीः नैतागुं शृङ्कां वित्तमयीमवाप्तो यस्यां मज्जन्ति बहवो मनुष्याः
दूरमेते विपरीते विशूषि अविद्यया च विद्येति ज्ञाता विद्यादिवीप्सनं नचिकेतसं मन्ये नत्वा कामा बहवो लोलुपन्ताम् अविद्यायामन्तरे वर्तमाना स्वयं धीरा पण्डितं मन्यमानाः दन्द्रं यमाना पर्यन्ति मूढा अन्धेनैव नीयमाना यथान्धाः न सां पराय प्रतिभाति बालं प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानी पुनः पुनर्वशमापद्यते मे श्रवणायापि बहुवीर्यो न लभ्य शृण्वन्तोऽपि बहवो यन्न विद्युः आश्चर्यो वक्ता कुशलोऽस्य शब्दाश्चर्यो ज्ञाता कुशलानुशिष्टः न नरेणावरेण प्रोक्तये सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्त्यनीयान्यतर्क्यमनुप्रमाणात् नैषा तर्केण मतिरापणेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ठा यान्त्वमापस्सत्यदुतिर्भतासि त्वा दृण्णो भयान् भूयान्नचिकेतप्रष्टाः जनां यहगुं सेवदिरित्यनित्यन्न ह्यध्रुवैः प्राप्स्यते ह्यध्रुवं ततो मया नाचिकेतश्चितोऽग्निरनित्रैः द्रव्यैः प्राप्तवानस्मि नित्यम् कामस्याप्त्यं जगतः प्रतिष्ठां क्रतोरानन्त्यमभयस्य पारम् स्तोममहदुरुगायं प्रतिष्ठां दृष्ट्वा धृत्या धीरो नचिकेतोऽत्यस्राक्षीः तन्दुर्दर्शं गूढमनुप्रविष्टं गुहायितं गह्वरेष्ठं पुराणम् अध्यात्मयोगादिगमेन देवं मत्वा धीरो अर्षशोकौ जहाति एतच्छ्रुत्वा सम्परिगृह्यमत्यप्रहृह्य धर्म्यमनुमेतमाप्य समोदते मोदनीयगुंहि लब्ध्वा विवृतगुं सद्मनचिकेतसं मन्ये अन्यत्र धर्मादन्यत्रास्मात् कृतात् अन्यत्र भूताश्च भव्याश्च यत्तत्पश्यसि तद्वदाम् सर्वे वेदा यत्पदमामनन्ति तपागुंसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदगुं सङ्ग्रहेण ब्रवीम्योमित्येतत् एतद्वेवाक्षरं ब्रह्म एतद्येवाक्षरं परम् एतद्येवाक्षरं ज्ञात्वा यो यदिच्छति तस्य तत् एतदालम्बनश्रेष्ठमेतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते न जायते म्रियते वा विपश्चिन्नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे हन्ता चेन्मन्यते हन्तुगुं हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतो नायगुं हन्ति न हन्यते अनोरणीयान्महतो महीयानात्मास्य जन्तोर्निहितो गुहायाम् तमक्रतुः पश्यति वेतशोको धातुप्रसादान्महिमानमात्मनः आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदं देवं मदन्यो ज्ञातुमर्हति अशरीरगुं शरीरेष्वणवस्थेष्वस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति नायमात्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन
यमेवैष वृणुते तेन लभ्यस्तस्यैष आत्मा विवृणुते तनूगुं स्वाम् नाभिरतो दुश्चरितान्नो शान्तो न समाहितः नाभिरतो दुश्चरितान्न शान्तो न समाहितः नाशान्तमानसो वापि प्रज्ञानेनैनमाप्नुयात् यस्य ब्रह्मचक्षत्रं शोभे भवत ओदनः मृत्युर्यस्योपशेषणं कयित्ता वेद यत्र सः ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे चायातपौ ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च त्रिनाचिकेताः यस्येतुरीजानानामक्षरं ब्रह्म यत्परम् अभयन्ति तीर्षतां पारन्नाचिकेतगुंसके महीम् आत्मानगुं रदिनं विद्धि शरीरगुं रथमेव तु बुद्धिं तु सारथिं विद्धि मनःप्रग्रहमेव च इन्द्रियाणि हयानाहुर्विषयागुंस्तेषु गोचराणुम् आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मनीषिणः यस्त्वविज्ञानवान् भवत्ययुक्तेन मनसा सदा तस्येन्द्रियाण्यवस्यानि दुष्टास्वा इव सारथेः यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वस्यानि सदस्वा इव सारथेः यस्त्वविज्ञानवान् भवत्यमनसस्कः सदा शुचिः न स तत्पदमाप्नोति सांसारं चाधिगच्छति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्मात् भूयो न जायते विज्ञानसारथिर्यस्तु मनःप्रग्रहवान् नरः सोऽध्वनः पारमाप्नोति तद्विष्णोः परमं पदम् इन्द्रियेभ्यः पराह्यद्दा अर्धेभ्यश्च परं मनः मनसस्तु परा बुद्धिर्बुद्धिरेत्मा महान्नरः महतः परमव्यक्तमव्यक्तात् पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परा गतिः एष सर्वेषु भूतेषु गूढात्मानः प्रकाशते दृश्यते त्वग्र्या बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यच्चेद्वान्मनसे प्राज्ञस्तद्यच्चेज्ञान आत्मनि ज्ञानमात्मनि महति नियच्चेत्तद्यच्चेच्छान्त आत्मनि उत्तिष्ठत जाग्रत प्राप्य वरान्निबोधत क्षुरस्य दारा निशिता दुरत्यया दुर्गं पदस्तत्कवयो वदन्ति अशब्दमस्पर्शमरूपमव्ययं तदा रसं नित्यमगन्धवच्चयतु अनाद्यनन्तं महतः परं ध्रुवन्निचाय्यत्तन्मृत्युमुखात् प्रमुच्यते नाचिकेतमुपाख्यानं मृत्युप्रोक्तगुं सनातनम् उक्त्वा श्रुत्वा च मेधावी ब्रह्मलोके महीयते य इमं परमं गुह्यं श्रावयेद्ब्रह्म संसदि प्रयतश्राद्धकाले वा तदानन्त्याय कल्पत इति। पराञ्चिकानिव्यतृणस्वयम्भोस्तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरप्रत्यगात्मानमैक्ष्यदावृत्तचक्षुरमृतत्वमिच्छन् पराचक्कामानुनुयन्ति बालास्ते वृत्योर्यन्ति विततस्य पाशम् अदधीरा अमृतत्वं विदित्वा ध्रुवमब्रुवेश्विहनः प्रार्थयन्ते
येन रूपं रसं गन्धं शब्दान् स्पर्शागुश्च मैथुनान् एतेनैव विजानाति किमत्र परिशिष्यते एतद्वै ततो स्वप्नान्तं जागरितान्तं चोभौ येनानुपश्यति महान्तं विभुमात्मानं मत्वा धीरो न शोचति य इमं मद्वदं वेद आत्मानं जीवमन्तिकातु ईशानं भूतभव्यस्य न ततो विजुगुप्सते एतद्वै ततो यः पूर्वं तपसो जातमद्भ्यः पूर्वमजायत गुहां प्रविश्य तिष्ठन्तयो भूतेभिर्व्यपश्यते एतद्वै ततो या प्राणेन सम्भवत्यति निर्देवतामयी गुहां प्रविश्य तिष्ठन्ति या भूतेभिर्व्यजायत एतद्वै ततो अरण्योर्निहितो जातवेदा गर्भ इव सुब्रुतो गर्भिणीभिः दिवे दिवे ईढ्यो जागृवद्भिर्हविष्मद्भिर्मनुष्येभिरग्निः एतद्वै ततो यदश्चोदेति सूर्योऽस्तं यत्र च गच्छति तं देवा सर्वे अर्पितास्तदुनात्येति कश्चन एतद्वै ततो यदेवेह तदमुत्र यदमुत्र तदन्विह मृत्योः स मृत्युमाप्नोति य इह नानेव पश्यति मनसैवेदमाप्तव्यं नेह नानास्ति किञ्चन मृत्योः स मृत्युं गच्छति य इह नानेव पश्यति अङ्गुष्टमात्रः पुरुषो मध्य आत्मनि तिष्ठति ईशानो भूतभव्यस्य न ततो विजुगुप्स्यते एतद्वै ततो अङ्गुष्टमात्रः पुरुषो ज्योतिरिवाधूमकः ईशानो भूतभव्यस्य स येवाद्यसवुस्वः एतद्वै ततो यतोदकं दुर्गे वृष्टं पर्वतेषु विधावति एवं धर्मान् पृथक् पश्यस्तैनेवानुविधावति एवं धर्मान् पृथक् पश्यं स्थानेवानुविधावति यतोदकं शुद्धे शुद्धमासिक्तं तादृगेव भवति एवं मुनेर्विजानत आत्मा भवति गौतमा पुरमेकादशद्वारमजस्या वक्रचेतसः अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते एतद्वै ततो अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदि सदतिधिर्धिरो न सतो नु सद्वरसद्धृतसद्योमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु ऊर्ध्वं प्राणमुन्नयत्यपानं प्रत्यगस्यति मध्ये वामनमासीनं विश्वे देवा उपासते अस्य विस्रंसमानस्य शरीरस्तस्य देहिनः देहाद्विमुच्यमानस्य किमत्र परिशिष्यते एतद्वै ततो न प्राणेन नापानेन मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति यस्मिन्नेतावुपाश्रितौ अन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यदा च मरणं प्राप्य आत्मा भवति गौतमा योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुशय्यन्ति यदा कर्म यदा श्रुतं य एष सुप्तेषु जागर्ति कामं कामं पुरुषो निर्मिमाणः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तस्मिन् लोकाश्रिताः सर्वे तदुनात्येति कश्चन एतद्वै ततो अग्निर्यदैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तदा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च वायुर्यदैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव
एकस्तदा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च सूर्यो यदा सर्वलोकस्य चक्षुर्न लिप्यते चाक्षुषैर्बाह्यदोषैः एकस्तदा सर्वभूतान्तरात्मा न लिप्यते लोकदुःखेन बाह्यः एको वशी सर्वभूतान्तरात्मा एकं रूपं बहुधा यः करोति तमात्मस्तय्येनुपश्यन्ति धीरास्तेषां सुखं शाश्वतन्नेतरेषाम् नित्यो नित्यानां चेतनश्चेतनानामेको बहूनाय्यो विदधाति कामान् तमात्मस्तय्येनुपश्यन्ति धीरास्तेषां शान्तिः शाश्वती नेतरेषाम् तदेतदिति मन्यन्ते निर्देश्यं परमं सुखं कदन्नु तद्विजानीयां किमु भाति विभाति वा न तत्र सूर्यो भाति न चन्द्रतारकन्नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति ऊर्ध्वमूलो वाक्शाकयेषोऽश्वत्थः सनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तस्मिन् लोकाश्रिता सर्वे तदुनात्येति कश्चन एतद्वै ततु यदिदं किञ्च जगत्सर्वं प्राणये यति निःसृतं महद्भयं वज्रमुद्यतय्य एतद्विदुरमृतास्ते भवन्ति भयादस्याग्निस्तपति भयात्तपति सूर्यः भयादिन्द्रश्च वायुश्च मृत्युर्धावति पञ्चमः इह चेदशकोद्बोद्धुं प्राक् शरीरस्य विश्रसः ततः सर्गेषु लोकेषु शरीरत्वाय कल्पते यदा आदर्शे तदा आत्मनि यदा स्वप्ने तदा पितृलोके यदाप्सु परिवददृशे तदा गन्धर्वलोके छायातपयोरिव ब्रह्मलोके इन्द्रियाणां पृथग्भावमुदयास्तमयौ चयतु पृथगुत्पद्यमानानां मत्वा धीरो न शोचति इन्द्रियेभ्यः परं मनो मनसः सत्त्वमुत्तमम् सत्त्वादधि महानात्मा महतो व्यक्तमुत्तमम् अव्यक्तात्तु परपुरुषो व्यापको लिङ्ग एव च यज्ञात्वा मुच्यते जन्तुरमृतत्वं च गच्छति न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनं हृदा मनीषा मनसा विक्लुप्तो य एतद्विदुरमृतास्ते भवन्ति यदा पञ्चावतिष्ठन्ते ज्ञानानि मनसा सह बुद्धिश्च न विशेष्टते तामाहुः परमां गतिं तायोगमिति मन्यन्ते स्थिरामिन्द्रियधारणम् अप्रमत्तस्तदा भवति योगो हि प्रभवाप्ययौ नैव वाचा न मनसा प्राप्तुं शक्यो न चक्षुषा आस्तीति ब्रुवतोऽन्यत्र कथं तदुपलभ्यते अस्तीत्येवोपलब्धव्यस्तत्त्वभावेन चोभयोः अस्तीत्येवोपलब्धव्यस्तत्त्वभावेन चोभयोः अस्तीत्येवोपलब्धस्य तत्त्वभावः प्रसीदति यदा सर्वे प्रमुच्यन्ते कामायेस्य हृदि स्थिताः अधमर्त्यो मृतो भवत्यत्र ब्रह्म समश्नुते यदा सर्वे प्रविद्यन्ते हृदयस्त्येह ग्रन्थ्रयः अधमर्त्यो मृतो भवत्येतावद्यनुशासनं चतञ्चैका च हृदयस्य नाड्यस्तासां मूर्धानमभिनिःसृतैका तयोर्ध्वमायन्नमृतत्वमेति विसङ्गन्यावुत्क्रमणे भवन्ति तयोर्ध्वमायन्नमृतत्वमेति
त्वमेति विश्वं गण्यावुत्क्रमणे भवन्ति अङ्गुष्टमात्रपुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वाच्चरीरात् प्रवृहेन्मुञ्जादिवेशिकान्धैर्येण तं विद्याचुक्रममृतं विद्याचुक्रममृतमिति मृत्युर्पोक्तान्नाचिकेतोदलब्ध्वा विद्यामेतां योगविधिं च कृष्णं ब्रह्मप्राप्तो विरजोऽभूद्विमृत्यरन्योऽप्येवं यो विदध्यात्ममेव। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः।